द्वितीयः सर्गः निशागमप्रतीक्षा। स सागरमनाधर्षमतिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थितां स्वस्थो ददर्शः। ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टः स्थितस्तत्र बभौ पुष्पमयो यथा योजनानां शतं श्रीमान् स्थित्वाप्युत्तमविक्रमः। अनिश्वसन् कपिस्तत्र नग्लानमधिगच्छति शतान्यहं योजनानां क्रमेयं सुबहून्यपि किं पुनः सागरस्यान्तं सङ्ख्यातं शतयोजनं। स तु वीर्यवतां श्रेष्ठः प्लवतामपि चोत्तमः जगामवेगवान् लङ्कां लङ्कयित्वा महोदधिं शाद्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति च मध्ये न जगाम नगवन्ति च शैलांश्च तरुभिश्चन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः। स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च स नगाग्रे स्थितां लङ्कां ददर्श पवनात्मजः। सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियालान् मुचुलिन्दांश्च कुटजान् केतकानपि प्रियङ्गून् गन्धपूर्णांश्च नीपान् सप्तच्छतांस्तथा असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् पवनाधूतमस्तकान् हंसकारण्डवाकीर्णा वापीः पद्मोपलायुताः अक्रीडान् विविधान् रम्यान् विविधाश्च जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वर्तोफलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः। समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां परिखाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां सीतापहरणात्तेन रावणेन सुरक्षितां समन्ताद्विचरद्भिश्च राक्षसैः कामरूपिभिः काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं गृहैश्च गृहसङ्काशैः शारदाम्बुदसन्निभैः पाण्डराभिः प्रतोलीभिरुच्छाभिरभिसंवृताम् अट्टालकशताकीर्णां पताकध्वजमालिनीं तोरणैः काञ्चनैर्दीप्तां लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्कां दिवि देवपुरीमिव गिरिमूर्ध्नि स्थितां लङ्कां पाण्डरैर्भवनैः शुभैः स ददर्श कपिः श्रीमान् पुरमाकाशकं यथा पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानामिवाकाशे ददर्श हनुमान् पुरीं वप्रप्राकारजघनां विपुलाम्बुवनाम्बरां शतघ्निशूलकेशान्तामट्टालकवतंसकां मनसेवकृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासनिलयप्रख्यमालिकन्तमिवाम्बरं ध्रियमाणमिवाकाशमुच्छ्रितैर्भवनोत्तमैः सम्पूर्णां राक्षसैर्घोरैर्नागैर्भोगवतीमिव अचिन्त्यां सुकृतां सुष्पां कुबेराद्धुषितां पुरा तंष्ट्रभिर्बहुभिः शूरैः शूलपट्टिशपाणिभिः रक्षितां राक्षसैर्घोरैर्गुहामाशीविषैरिव तस्याश्च महतीं गुप्तिं सागरञ्च समीक्ष्य सः रावणञ्च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयो भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां तु विषमां दुर्गां लङ्कां रावणपालितां प्राप्यापि स महाबाहुः किं करिष्यति राघवः अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्णामेव हि गतिर्वानराणां महात्मनां वालिपुत्रस्य नीलस्य मम राज्ञस्य धीमतः यावज्जानामि वैदेहीं यत् जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः किरशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदयेरतः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालो मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनुमांश्चिन्तयामास विश्वस्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यं रामस्य विदितात्मनः एकामेकश्च पश्येयं रहिते जनकात्मजां भूताश्चार्था विपद्यन्ते देशकालविरोधिताः विक्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते गाथयन्ति हि कार्याणि दूताः पण्डितमानिनः
न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न भवेद् वृथा मयि दृष्टे तु रक्षोभिरामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुमविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातश्चरेदिति मतिर्मम न ह्यस्त्यविदितं किञ्चित् राक्षसानां बलीयसाम् याहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्थश्च हीयते तदहं स्वेन रूपेण रजन्यां ह्रस्वताङ्गतः लङ्कामभिगमिष्यामि राघवास्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदं विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आचचक्षे तदा वीरो वैदेह्यादर्शनोत्सुकः सूर्ये चास्तङ्गते रात्रौ देहं संक्षिप्य मारुतिः पृषदंशकमात्रः सन्न बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान् स्तूर्णमुत्पुत्य वीर्यवान् प्रविवेशपुरीं रम्यां सुविभक्तमहापथां प्रासादमालाविततां स्तम्भैः काञ्चनराजितैः शातकुम्भमयैर्जालैर्गन्धर्वनगरोपमां सप्तभ्रौमाष्टभौमैश्च स ददर्श महापुरीं तलैः स्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैडूर्यमणिचित्रैश्च मुक्ताजालविराजितैः तलैः शुशुभिरेतानि भवनान्यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकारां दृष्ट्वा लङ्कां महाकपिः आसीद्विषण्णो हृष्टश्च वैदेह्यादर्शनोत्सुकः स पाण्डवरोद्विग्धविमानमालिनी महार्हजाम्बूनजालतोरणां यशस्विनीं रावणबाहुपालितां कृपाचरैर्भीमफलैः समावृतां चन्द्रोऽपि साचिव्यमिमास्य कुर्वन् तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकः उत्तिष्ठते नैकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णमुद्गच्छमानं व्यवभासमानं ददर्शचन्द्रं स कपिप्रवीरः पोप्लूयमानं सरसीवहंसम् इत्याश्रे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे निशागमप्रतीक्षा नाम द्वितीयः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।